गणपतिगुं हवामहे गणपतिमिति गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजम् ब्रह्मणाम् ज्येष्ठराजमिति ज्येष्ठा राजम् ब्रह्मणाम् ब्रह्मणः ब्रह्मणस्पते पता आनः न शृण्वन्नोतिभिः ऊतिभिः सीदा ऊतिभिरित्यूतिभिः सीदसादनम् सादनमिति सादनम् गावो वै वा एतत्सत्रम् सत्रमासता आसता शृङ्गाः अशृङ्गाः सतीः सतीः शृङ्गाणि शिशासन्तीः तासाम् दशमासाः मासा निषण्णा आसन् निषण्णा इति निसन्नाः आसन्नथा अथ शृङ्गाण्यजायन्त अजायन्तताः ता अरात्स्मोत् उत्तिष्ठामा वा अवतम् तङ्गावम् काममरुत्स्महि येन कामेन न्यषदामेति नि असदामा उतो त्वयि अब्रुवन्नर्धाः अर्धा वा यावतीर्वा वासामहे आसामः इमौ द्वादशौ मासौ संवत्सरं सम्पाद्य संवत्सरमिति संवत्सरम् सम्पाद्येति सम्पाद्य उत्तिष्ठामा तिष्ठामेति इति तासाम् द्वादशे मासि शृङ्गाणि प्रावर्तन्त अवर्तन्त श्रद्धया वा श्रद्धयेति श्रद्धया वा श्रद्धया अश्रद्धया वा अश्रद्धयेत्यश्रद्धया वाताः ता इमायाः यास्तु पराः तु परा उभयो वावताः ता आर्धवनुयाः याश्च शृङ्गाण्यसन्वन्याः याश्च अवारुन्धतद्धोऽपि अवारुन्धतेत्यवा अरुन्धत
अर्धोति दशसु दशसु मासु दशस्विति दशासु मासु उत्तिष्ठन् उत्तिष्ठन् रुध्नोति उत्तिष्ठन्नित्युत्तिष्ठन् अर्धोति द्वादशसु द्वादशसु यः द्वादशस्विति द्वादशासु य एवम् वेद वेद पदेन खलु खलु वै वा एते यन्ति विन्दति खलु खलु वै पदेन यन्तत् तद्वै वा एतदृद्धम् तद्धमयनम् तस्मादेतत् गोसनीति गोसनी प्रथमे मासि पृष्ठान्युपयन्ति यन्ति मध्यम उपयन्ति यन्त्युत्तमे उत्तम उत्तम इत्युत्तमे उपयन्ति यन्ति तदाहुः आहुर्याम् वै त्रिरेकस्य एकस्याह्नः उपसीदन्ति दह्रम् उपसीदन्तीत्युपसीदन्ति दह्रम् वै सा अपराभ्याम् दोहाभ्याम् दुहेथा अथ कुतः सा धोक्ष्यते यान् द्वादश कृत्वा उपसीदन्तीत्युपसीदन्ति इति संवत्सरम् संवत्सरमिति संवत्सरम् सम्पाद्योक्तमे सम्पाद्येति सम्पाद्य उत्तमे मासि उत्तम इत्युत्तमे मासि पृष्ठान्युपेयुः तद्यजमानाः यज्ञम् पशूनवा रुन्धते समुद्रम् वै वा एतेन वारम् अनवारमपारम् अपारम् प्लवन्ते ये संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्ति यत् उपयन्तीत्युपयन्ति यद्बृहद्रथन्तरे अन्वर्जेयुः बृहद्रथन्तरे इति बृहत् रथन्तरे अन्वर्जेयुर्यथा अन्वर्जेयुरित्यनु अर्जेयुः यथा मध्ये समुद्रस्य प्लवमन्वर्जेयुः अन्वर्जेयुस्तादृगो अन्वर्जेयुरित्यनु अर्जेयुः तदनुत्सर्गम् बृहद्रथन्तराभ्याम् अनुत्सर्गमित्यनुत्सर्गम् बृहद्रथन्तराभ्यामिति बृहत् रथन्तराभ्याम् इत्वा प्रतिष्ठाम् गच्छन्ति प्रतिष्ठामिति प्रतिष्ठाम्
गच्छन्ति सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः कामेभ्यः सन्धिः सन्धिर्दुहे सन्धिरिति सन्धिः दुहे तद्यजमानाः यजमानाः सर्वान् कामानव अवरुन्धते रुन्धत इति रुन्धते समान्यतः अजो भवन्ति मनुष्यलोकः मनुष्यलोको वै मनुष्यलोक इति मनुष्यलोकः वा अजः अजो मनुष्यलोकात् मनुष्यलोकादेव मनुष्यलोकादिति मनुष्यलोकात् एव नयन्ति यन्त्यन्यदन्यत् अन्यदन्यत्साम अन्यदन्यदित्यन्यत् अन्यत् साम भवति देवलोकः देवलोको वै देवलोक इति देवलोकः वै साम देवलोकात् देवलोकादेव देवलोकादिति देवलोकात् अन्यमन्यम् मनुष्यलोकम् अन्यमन्यमित्यन्यम् मनुष्यलोकम् प्रत्यवरोहन्तः मनुष्यलोकमिति मनुष्यलोकम् प्रत्यवरोहन्तो यन्ति प्रत्यवरोहन्त इति प्रति अवरोहन्तः यन्ति जगतीमग्रे अग्र उपयन्ति यन्ति जगतीम् वै छन्दागुंसि प्रत्यवरोहन्त्याग्रयणम् प्रत्यवरोहन्तीति प्रति अवरोहन्ति आग्रयणम् ग्रहा बृहत्पृष्ठानि त्रयस्त्रिगोषमिति त्रयः त्रिगोषम् अस्माज्यायागुंसम् कनीयान् प्रत्यवरोहति वैश्वकर्मणः प्रत्यवरोहतीति प्रति अवरोहति वैश्वकर्मणो गृह्यते वैश्वकर्मण इति वैश्वकर्मणः गृह्यते विश्वान्येव तेन कर्माणि यजमाना अवरुन्धते रुन्धत आदित्यो गृह्यत इयम् वै वा अस्यामेव पूरि तिष्ठन्त्यन्योन्यो गृह्येते अन्योन्य इत्यन्यः अन्यः गृह्येते मिथुनत्वाय गृह्येते इति गृह्येते मिथुनत्वाय प्रजात्यै मिथुनत्वायेति मिथुनत्वाय प्रजात्या अवान्तरम् प्रजात्या इति प्राजात्यै अवान्तरम् वै अवान्तरमित्यवान्तरम् वै दशरात्रेण प्रजापतिः दशरात्रेणेति दशरात्रेण प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्राजाः असृजत यद्दशरात्रः
दशरात्रो भवति दशरात्र इति दशरात्रः भवति प्रजाः प्रजा एव प्रजा इति प्राजाः एव तद्यजमानाः यजमानाः सृजन्ते सृजन्त एतागुंह हवै मा उदङ्कः उदङ्कः शौल्बायनः शौल्बायनः सत्रस्य अर्धिमुवाच उवाच यद्दशरात्रः दशरात्रो यत् दशरात्र इति दशरात्रः यद्दशरात्रः दशरात्रो भवति दशरात्र इति दशरात्रः भवति सत्रस्य अध्याधो अधो यत् अधो इत्यधो यदेव एव पूर्वेष्वहस्सु अहस्सु विलोम अहस्येत्यहसु विलोम क्रियते विलोमेति विलोम क्रियते तस्यैव एवैषा एषा शान्तिः शान्तिः यदि सोमौ सगोषुतौ स्याताम् सगोषुताविति संसुतौ स्याताम् महति रात्रियै प्रातरनुवाकमुपाकुर्यात् प्रातरनुवाकमिति प्रातः अनुवाकम् उपाकुर्यात् पूर्वः आकुर्यात् पूर्वो वाचम् पूर्वः पूर्वो देवताः पूर्वः पूर्वश्छन्दागुंसि वृन्दे वृषण्वतीम् प्रतिपदम् वृषण्वतीमिति वृषण्वतीम् प्रतिपदम् कुर्यात् प्रतिपदमिति प्रतिपदम् कुर्यात् प्रातः सवनादेव प्रातः सवनादिति प्रातः सवनाद् एषामिन्द्रम् वृङ्देऽधो अधो खलु अधो इत्यधो खल्वाहुः आहुः सवनमुखे कार्या सवनमुखे इति सवनमुखे कार्येति इति सवनमुखादेव सवनमुखादिति सवनमुखात् एषामिन्द्रम् वृङ्गे संवेशायेति संवेशाय उपवेशाय गायत्र्याः उपवेशायेत्युपवेशाय गायत्र्यास्त्रिष्टुभः जगत्या अधुष्टुभः अनुष्टुभः पञ्चाः अनुष्टुभ इत्यनुष्टुभः पञ्चा अभिभूत्यै स्वाहा अभिभूत्या इत्यभिभूत्यै स्वाहा छन्दागुंसि वै संवेश उपवेशः संवेश इति संवेशः उपवेशश्छन्दोभिः उपवेश इत्युपवेशः छन्दोभिरेव छन्दोभिरिति छन्दः एवैषाम् छन्दागुंसि वृन्दे
वृङ्क्ते सजनीयम् सजनीयगोशस्यम् सजनीयमिति सा जनीयम् शस्यगो विहव्यम् विहव्यगोशस्यम् विहव्यमिति विहव्यम् शस्यमगस्त्यस्य अगस्त्यस्य कयाशुभेयम् कयाशुभेयगोशस्यम् कयाशुभेयमिति कयाशुभेयम् शस्यमेतावत् एतावद्वै वास्ति अस्ति यावत् यावदेतत् एतद्यावत् यावदेवा एवास्ति अस्ति तत् तदेषाम् येषाम् वृङ्क्ते वृङ्क्ते यदि यदि प्रातः सवने कलशः प्रातः सवन इति प्रातः सवने कलशो दीर्येत दीर्येत वैष्णवीषु वैष्णवीषु शिबिविष्टवतीषु शिबिविष्टवतीषु स्तवीरन् शिबिविष्टवतीष्विति शिबिविष्टावतीषु स्तवीरन् यत् यद्वै वै यज्ञस्य यज्ञस्यातिरिच्यते अतिरिच्यते विष्णुम् अतिरिच्यत इत्यतिरिच्यते विष्णुम् तत् तच्छिबिविष्टम् शिबिविष्टमभि शिबिविष्टमिति शिबिविष्टम् अभ्यति अतिरिच्यते रिच्यते तत् तद्विष्णुः विष्णुः शिबिविष्टः शिबिविष्टोऽतिरिक्ते शिबिविष्ट इति शिबिविष्टः अतिरिक्त एव अतिरिक्त इत्यतिरिक्ते एवातिरिक्तम् अतिरिक्तम् दधाति अतिरिक्तमित्यतिरिक्तम् दधात्यथो अथो अतिरिक्तेन अथो इत्यथो अतिरिक्तेनैव अतिरिक्तेनेत्यतिरिक्तेन एवातिरिक्तम् अतिरिक्तमाप्त्वा अतिरिक्तमित्यतिरिक्तम् आप्त्वा वा अवरुन्धते रुन्धते यदि यदि मध्यन्दिने वीर्येत दीर्येत वषट्कारनिधनम् वषट्कारनिधनपुंसाम वषट्कारनिधनमिति वषट्कारनिधनम् साम कुर्युः कुर्युर्वषट्कारः वषट्कारो वै वषट्कार इति वषट्कारः वै यज्ञस्य यज्ञस्य प्रतिष्ठा प्रतिष्ठा प्रतिष्ठाम् प्रतिष्ठाति प्रतिष्ठा प्रतिष्ठामेव प्रतिष्ठामिति प्रतिष्ठाम् एवैनद्गमयन्ति गमयन्ति यदि यदि तृतीयसवने कलशः तृतीयसवन एतत् तृतीयसवन इति तृतीयसवने एतदेव एवेत्येव षडहैर्मासान् षडहैरिति षडहैः मासान् सम्पाद्य सम्पाद्याः सम्पाद्येति सम्पाद्य आहरतु उत्सृजन्ति सृजन्ति षडहैः षडहैर्हि षडहैरिति षडहैः हि मासान् मासान् सम्पश्यन्ति सम्पश्यन्त्यर्धमासैः सम्पश्यन्तीति सम्पश्यन्ति अर्धमासैर्मासान् अर्धमासैरित्यर्धमासैः मासान् सम्पाद्य सम्पाद्याः सम्पाद्येति सम्पाद्य आहरतु उत्सृजन्ति सृजन्त्यर्धमासैः अर्धमासैर्हि अर्धमासैरित्यर्धमासैः हि मासान् मासान् सम्पश्यन्ति सम्पश्यन्त्यमावास्यया सम्पश्यन्तीति सम्पश्यन्ति अमावास्यया मासान् अमावास्ययेत्यमावास्यया मासान् सम्पाद्य सम्पाद्याः
सम्पाद्येति सम्पाद्य अहरुदु उत्सृजन्ति सृजन्त्यमावास्यया अमावास्यया हि अमावास्ययेत्यमावास्यया हि मासान् सम्पश्यन्ति सम्पश्यन्ति पौर्णमास्या पौर्णश्यन्तीति सम्पश्यन्ति पौर्णमास्या मासान् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्य सम्पाद्याः सम्पाद्येति सम्पाद्य अहरुदु उत्सृजन्ति सृजन्ति पौर्णमास्या पौर्णमास्या हि पौर्णमास्येति पौर्णमास्या हि मासान् सम्पश्यन्ति सम्पश्यन्ति यः सम्पश्यन्तीति सम्पश्यन्ति यो वै पूर्णे पूर्णासिञ्चति आसिञ्चति परा आसिञ्चतीत्यासिञ्चति परासः ससिञ्चति सिञ्चति यः पूर्णादुदचति उदचति प्राणम् उदचतीत्युतो अचति प्राणमस्मिन् प्राणमिति प्राणम् अस्मिन् सः स दधाति दधाति यत् यत्पौर्णमास्या पौर्णमास्या मासान् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्य सम्पाद्याः सम्पाद्येति सम्पाद्य अहरुदु उत्सृजन्ति संवत्सरायैव संवत्सरायेति संवत्सराय एव तत्प्राणम् प्राणम् दधति प्राणमिति प्राणम् दधति तदनु अनुसत्रिणः सत्रिणः प्राणन्ति अनन्ति तदः अहर्ना नोत्सुदेयुः उत्सुदेयुर्यथा उत्सुदेयुरित्युतो सृदेयुः यथा धृतिः धृतिरुपनद्धः उपनद्धो विपतति उपनद्ध इत्युपनद्धः विपतत्येवम् विपततीति विपतति एवगो संवत्सरः संवत्सरो वि संवत्सर इति संवत्सरः विपतेत् पतेदार्तिम् आर्तिमा आर्चेयुः अर्चेयुर्यत् यत्पौर्णमास्या पौर्णमास्या मासान् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्य सम्पाद्याः सम्पाद्येति सम्पाद्य अहरुत्सृजन्ति उत्सृजन्ति संवत्सराय उत्सृजन्तीत्युतो सृजन्ति संवत्सरायैव संवत्सरायेति संवत्सराय एव तदुदानम् उदानम् दधति उदानमित्युतो अनम् दधति तदनु अनुसत्रिणः सत्रिण उतो उदनन्ति अनन्तिना नार्तिम् आर्तिमा आर्चेयुः अर्चेयुर्यत् पौर्णमासे पौर्णमासे इति पौर्णमासे वै मासानाम् देवानागु सुतः सुतो यत्पौर्णमास्या पौर्णमास्या मासान् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्य सम्पाद्याः सम्पाद्येति सम्पाद्य अहरुत्सृजन्ति उत्सृजन्ति देवानाम् उत्सृजन्तीत्युतो सृजन्ति देवानामेव एव तद्यज्ञेन यज्ञेन यज्ञम् प्रत्यवरोहन्ति प्रत्यवरोहन्तीति प्रति अवरोहन्ति वै वा एतद्यज्ञम् छन्दन्ति यत् षडः सन्ततम् षडः सन्ततगो सन्तम्
षडः सन्ततमिति षडः सन्ततम् सन्तमथ अथाहः अहरुत्सृजन्ति उत्सृजन्ति प्राजापत्यम् उत्सृजन्तीत्युतो सृजन्ति प्राजापत्यम् पशुम् प्राजापत्यमिति प्राजापत्यम् पशुमा आलभन्ते लभन्ते प्रजापतिः प्रजापतिः सर्वाः प्रजापतिरिति प्रजापतिः सर्वा देवताः देवता देवताभिः देवताभिरेव एव यज्ञम् यज्ञघोषम् सन्तन्वन्ति तन्वन्ति यन्ति यन्ति वै वा एते एते सवनात् सवनाद्ये येहः अहरुत्सृजन्ति उत्सृजन्ति तुरीयम् उत्सृजन्तीत्युतो सृजन्ति तुरीयम् खलु खलु वै वा एतत् एतत् सवनम् सवनं यत् यत्सान्नाय्यम् सान्नाय्यम् यत् सान्नाय्यमिति सान्नाय्यम् यत्सान्नाय्यम् सान्नाय्यम् भवति सान्नाय्यमिति सान्नाय्यम् भवति तेनैव एव सवनात् सवनान्न नयन्ति यन्ति समुपहूय समुपहूय भक्षयन्ति समुपहूयेति समुपहूय भक्षयन्ते तत्सोमपीठाः एतत्सोमपीठा हि एतत्सोमपीठा इत्येतत् सोमपीठाः एतर्हि यथायतनम् यथायतनम् वै यथायतनमिति यथायतनम् वा एतेषाम् एतेषागो सवनभाजः सवनभाजो देवताः सवनभाज इति सवनभाजः देवता गच्छन्ति गच्छन्ति येहः अहरुत्सृजन्ति उत्सृजन्त्यनुसवनम् उत्सृजन्तीत्युतो सृजन्ति अनुसवनम् पुरोडाशान् अनुसवनमित्यनुसवनम् पुरोडाशान्निः निर्भवन्ति भवन्ति यथायतनात् यथायतनादेव यथायतनादिति यथा आयतनात् एव सवनभाजः सवनभाजो देवताः सवनभाज इति सवनभाजः देवता अवरुन्धते रुन्धते अष्टाकपालान् प्रातः सवने अष्टाकपालानित्यष्टाकपालान् प्रातः सवन एकादशकपालान् प्रातः सवन इति प्रातः सवने एकादशकपालान् माध्यन्दिने एकादशकपालानित्येकादशकपालान् माध्यन्दिने सवने सवने द्वादशकपालान् द्वादशकपालानुस्तृतीयसवने द्वादशकपालानिति द्वादशकपालान् तृतीयसवने छन्दागुंसि तृतीयसवन इति तृतीयसवने छन्दागुस्येव एवाप्त्वा आप्त्वा अवरुन्धते रुन्धते वैश्वदेवम् वैश्वदेवम् चरुम् वैश्वदेवमिति वैश्वदेवम् चरुम् तृतीयसवने तृतीयसवने निः तृतीयसवन इति तृतीयसवने निर्भवन्ति भवन्ति वैश्वदेवम् वैश्वदेवम् वै वैश्वदेवमिति वैश्वदेवम् वै तृतीयसवनम् तृतीयसवनम् तेन तृतीयसवनमिति तृतीयसवनम् तेनैव एव तृतीयसवनात् तृतीयसवनान्न तृतीयसवनादिति तृतीयसवनात् नयन्ति यन्तीति यन्ति उत्सृज्यामित्युतो सृज्याम् नोत्सृज्याम् उत्सृज्यामिति उत्सृज्यामित्युतो सृज्याम् इति मीमांसन्ते ब्रह्मवादिनः
ब्रह्मवादिनः सत् ब्रह्मवादिन इति ब्रह्मवादिनः तदाहुः आहुरुत्सृज्यम् उत्सृज्यमेव उत्सृज्यमित्युदोत्सृज्यम् एवेति इत्यमावास्यायाम् अमावास्यायाम् च अमावास्यायामित्यमावास्यायाम् च पौर्णमास्याम् पौर्णमास्याम् च पौर्णमास्यामिति पौर्णमास्याम् चोत्सृज्यम् उत्सृज्यमिति उत्सृज्यमित्युदोत्सृज्यम् इत्याहुः आहुरेते एते हि यज्ञम् यज्ञम् महतः महत इति ते तु ते इति ते पावन नोत्सृज्ये उत्सृज्ये इति उत्सृज्ये इत्युदोत्सृज्ये इत्याहुः आहुरे ये अवान्तरम् ये अवान्तरम् यज्ञम् अवान्तरमित्यवान्तरम् यज्ञम् भेजाते इति भेजाते इति या प्रथमा व्यष्टका तस्याम् व्यष्टकेति अष्टका तस्याम् उत्सृज्यमिति उत्सृज्यमित्युदोत्सृज्यम् इत्याहुः आहुरेषः एष वै मासः मासो विशरः विशर इति विशरः इति नारिष्टम् आरिष्टमुदु आरिष्टमित्यादिष्टम् उत्सृजेयुः सृजेयुर्यत् यदादिष्टम् आदिष्टमुत्सृजेयुः आदिष्टमित्यादिष्टम् उत्सृजेयुर्यादृशे उत्सृजेयुरित्युदोत्सृजेयुः यादृशे पुनः पर्याप्लावे मध्ये पर्याप्लाव इति आप्लावे मध्ये षडहस्य सम्पद्येत षडहस्येति षडहस्य सम्पद्येत षडहैः सम्पद्येतेति सम्पद्येत षडहैर्मासान् षडहैरिति षडहैः मासान् सम्पाद्ययत् सम्पाद्येति सम्पाद्य यत्सप्तममहः तस्मिन् उत्सृजेयुः सुजेयुस्तत् तदग्नये वसुमते पुरोणाशम् वसुमत इति वसुमते पुरोणाशमष्टाकपालम् अष्टाकपालमित्यष्टाकपालम् निर्वपेयुः वपेयुरैन्द्रम् ऐन्द्रम् दधीन्द्राय मरुत्वते पुरोणाशमेकादशकपालम् एकादशकपालम् वैश्वदेवम् एकादशकपालमित्येकादशकपालम् वैश्वदेवम् वैश्वदेवमिति वैश्वदेवम् द्वादशकपालमिति द्वादशकपालम् अग्नेर्वै वसुमतः प्रातः सवनम् वसुमत इति वसुमतः प्रातः सवनम् यत् प्रातः सवनमिति प्रातः सवनम् यदग्नये वसुमते पुरोणाशम् वसुमत इति वसुमते पुरोणाशमष्टाकपालम् अष्टाकपालम् निर्वपन्ति अष्टाकपालमित्यष्टाकपालम् निर्वपन्ति देवताम् निर्वपन्तीति निवपन्ति देवतामेव तद्भागिनीम् कुर्वन्ति सवनमष्टाभिरुपयन्ति यन्ति यदैन्द्रम्
ऐन्द्रम् दधि दधि भवति भवतीन्द्रान् इन्द्रमेव एव तत् तद्भागधेयात् भागधेयान्न भागधेयादिति भागधेयात् न च्यावयन्ति च्यावयन्तीन्द्रस्य इन्द्रस्य वै मरुत्वतः मरुत्वतो माध्यन्दिनम् मरुत्वत इति सवनम् सवनय्युतो यदिन्द्राय इन्द्राय मरुत्वते मरुत्वते पुरोडाशम् पुरोडाशमेकादशकपालम् एकादशकपालम् निर्वपन्ति एकादशकपालमित्येकादशकपालम् निर्वपन्ति देवताम् निर्वपन्तीति निःवपन्ति देवतामेव एव तद्भागिनीम् भागिनीम् कुर्वन्ति सवनम् सवनमेकादशभिः एकादशभिरुप एकादशभिरित्येकादशाभिः उपयन्ति यन्ति विश्वेषाम् वै देवानाम् ऋभुमताम् तृतीयसवनम् ऋभुमतामित्युर्भुमताम् तृतीयसवनम् यत् तृतीयसवनमिति तृतीयसवनम् यद्वैश्वदेवम् वैश्वदेवम् द्वादशकपालम् वैश्वदेवमिति वैश्वदेवम् द्वादशकपालम् निर्वपन्ति द्वादशकपालमिति द्वादशकपालम् निर्वपन्ति देवताः निर्वपन्तीति निःवपन्ति देवता एव तद्भागिनीः भागिनीः कुर्वन्ति सवनम् द्वादशभिः द्वादशभिरुप द्वादशभिरिति द्वादशाभिः उपयन्ति कान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। Om Namo